पदन्यासक्रीडा पदन्यासक्रीडा परिचयमिवारब्धुमनसः परिचयमिवारब्धुमनसः पदन्यासक्रीडा पदन्यासक्रीडा परिचयमिवारब्धुमनसः परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलम् स्खलन्तस्ते खेलम् भवनकलहंसा न जहति भवनकलहंसा न जहति स्खलन्तस्ते खेलम् स्खलन्तस्ते खेलम् भवनकलहंसा न जहति भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणित सुभगमणिमञ्जीररणित अतस्तेषां शिक्षां सुभगमणिमञ्जीररणित सुभगमणिमञ्जीररणित छलात् आचक्षाणं चरणकमलं चारुचरिते चरणकमलं चारुचरिते छलात् आचक्षाणं चरणकमलं चारुचरिते चरणकमलं चारुचरिते पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलम् भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणित छलात् आचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रसैव दृशां दोग्धिकुतुकम् शरीरी शृङ्गारो रसैव दृशां दोग्धिकुतुकम् गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रसैव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे
दृशदुपलशोभाकुचतटे शिरीशाभाचित्ते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे दृशदुपलशोभाकुचतटे भृशं तन्वी मध्ये भृशं तन्वी मध्ये पृथुरसिजारोहविषये पृथुरुरसिजारोहविषये भृशं तन्वी मध्ये भृशं तन्वी मध्ये पृथुरसिजारोहविषये पृथुरुरसिजारोहविषये जगत्रातुं शम्भोः जगत्रातुं शम्भोः जयति करुणा काचिदरुणा जयति करुणा काचिदरुणा जगत्रातुं शम्भोः जगत्रातुं शम्भोः जयति करुणा काचिदरुणा जयति करुणा काचिदरुणा अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे भृशं तन्वी मध्ये पृथुरसिजारोहविषये जगत्रातुं शम्भोः जयति करुणा काचिदरुणा कलङ्कः कस्तूरी कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् रजनिकरबिम्बं जलमयम् कलङ्कः कस्तूरी कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् रजनिकरबिम्बं जलमयम् कलाभिः कर्पूरैः कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् मरकतकरण्डं निबिदितम् कलाभिः कर्पूरैः कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् मरकतकरण्डं निबिदितम् अतस्त्वद्भोगेन अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् प्रतिदिनमिदं रिक्तकुहरम् अतस्त्वद्भोगेन अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो विधिर्भूयो भूयो निबिडयति नूनं तव कृते निबिडयति नूनं तव कृते विधिर्भूयो भूयो विधिर्भूयो भूयो निबिडयति नूनं तव कृते निबिडयति नूनं तव कृते कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः पुरमसि ततस्त्वच्चरणयोः पुरारातेरन्तः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा सपर्या मर्यादा तरलकरणानाम् असुलभा तरलकरणानाम् असुलभा सपर्या मर्यादा सपर्या मर्यादा तरलकरणानाम् असुलभा तरलकरणानाम् असुलभा तथा ह्येते नीताः तथा ह्येते नीताः शतमखमुखा सिद्धिमतुलाम् शतमखमुखा सिद्धिमतुलाम् तथा ह्येते नीताः तथा ह्येते नीताः शतमखमुखा सिद्धिमतुलाम् शतमखमुखा सिद्धिमतुलाम् तव द्वारोपान्तः तव द्वारोपान्तः
तद्वारोपान्तः तिथिभिरणिमाध्याभिरमराः तिथिभिरणिमाद्याभिरमराः तव द्वारोपान्तः तव द्वारोपान्तः तिथिभिरणिमाध्याभिरमराः तिथिभिरणिमाद्याभिरमराः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानामसुलभा तथा हेते नीताः शतमखमुखा सिद्धिमतुला तव द्वारोपान्तः तिथिभिरणिमाद्याभिरमराः कलत्रं वैधात्रं कलत्रं वैधात्रं कति कति भजन्ते न कवयः कति कति भजन्ते न कवयः कलत्रं वैधात्रं कलत्रं वैधात्रं कति कति भजन्ते न कवयः कति कति भजन्ते न कवयः श्रियो देव्या को वा श्रियो देव्या को वा न भवति पतिकैरपि धनैः न भवति पतिकैरपि धनैः श्रियो देव्या को वा श्रियो देव्या को वा न भवति पतिकैरपि धनैः न भवति पतिकैरपि धनैः महादेवं हित्वा महादेवं हित्वा तव सति सती नाम चरमे तव सति सती नाम चरमे महादेवं हित्वा महादेवं हित्वा तव सति सती नाम चरमे तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः कुरवकतरोरप्यसुलभः कुचाभ्यामासङ्गः कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः कुरवकतरोरप्यसुलभः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिकैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरा माहुर्देवीं गिरा माहुर्देवीं द्रुहिणगृहिणीम् आगमविदो द्रुहिणगृहिणीम् आगमविदो गिरा माहुर्देवीं गिरा माहुर्देवीं द्रुहिणगृहिणीम् आगमविदो द्रुहिणगृहिणीम् आगमविदो हरेः पत्नीं पद्मां हरे पत्नीं पद्मां हरसहचरीम् अद्रितनयां हरसहचरीम् अद्रितनयां हरेः पत्नीं पद्मां हरे पत्नीं पद्मां हरसहचरीम् अद्रितनयां हरसहचरीम् अद्रितनयां तुरीया कापि त्वं तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा दुरधिगमनिस्सीममहिमा तुरीया कापि त्वं तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा दुरधिगमनिस्सीममहिमा महामाया विश्वं महामाया विश्वं भ्रमयसि परब्रह्ममहिषी भ्रमयसि परब्रह्ममहिषी महामाया विश्वं महामाया विश्वं भ्रमयसि परब्रह्ममहिषी भ्रमयसि परब्रह्ममहिषी गिरा माहुर्देवीं द्रुहिणगृहिणीम् आगमविदो हरे पत्नीं पद्मां हरसहचरीम् अद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा
महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मातः कथय कलितालक्तकरसं कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेजनजलम् पिबेयं विद्यार्थी तव चरणनिर्नेजनजलम् प्रकृत्या मूकानां अपि च कविता कारणतया प्रकृत्या मूकानां अपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् कदा धत्ते वाणी मुखकमलताम्बूलरसताम् कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेजनजलम् प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः
प्रदीपज्वालाभिः प्रदीपज्वालाभिः दिवसकरनीराजनविधिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो सुधासूतेश्चन्द्रो फलजललवैरर्घ्यरचना फलजललवैरर्घ्यरचना सुधासूतेश्चन्द्रो सुधासूतेश्चन्द्रो फलजललवैरर्घ्यरचना फलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् सलिलनिधिसौहित्यकरणम् स्वकीयैरम्भोभिः स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिः त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाग्भिः त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् इति श्री आदिशंकर भगवत्पादकृत श्री सौन्दर्यलहरी सम्पूर्णम्।